महालक्ष्मी नमोस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोस्तुते। सिद्धिबुद्धिप्रदे देवी मुक्तिमुक्तिप्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोस्तुते। स्थूलसूक्ष्म महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर महालक्ष्मी नमोस्तुते। श्वेतांबरधरे देवी नानालंकारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोस्तुते। महालक्ष्मी अष्टकस्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः द्विकालं यः पठे नित्यं महाशत्रुविनाशनं। महालक्ष्मी भवे नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी स्तोत्र संपूर्णम्। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे परमविष्णवे नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैष्णवायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेव्याभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्यापेकं परायणं स्तुवन्तं कं तनुर्जन्तं प्राप्नुर्महाशुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं च पन्नुमते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगद्गुरुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततो स्थितः। तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चयन्नरः सदा। परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो यः पिता। यतः सर्वाणि भूतानि भवत्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूतले विष्णोर्नाम सहस्रं मे शृणुवापवयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्ना सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप्तः देवो भगवान् देवकीसुतः। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपं वैज्ञानिकं नमामि पुरुषोत्तमः। श्रीवेदव्यास उवाच ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमाला मन्त्रस्य श्रीभगवान् वेदव्यास
व्यास ऋषी अनुष्टुप छंदः श्रीकृष्ण परमात्मा देवता अमृतांशुद्भवो भानुरिति बीजं देवकी नंदन सृष्टेति शक्तिः त्रिसामासामगसामेति हृदयं शङ्खवृन्नन्दति चक्रीति कीलकं शारदन्धर्मागदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्यति कवचम् उद्भवः शोभनो देव इति परमो मन्त्रः श्रीमहाविष्णुप्रीत्यर्थे विष्णोर्दिव्यसहस्रनाम जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं विदिध्यानम्। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मलप्रभुः विश्वकर्मा मनुस्पष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः स्त्रीकुटुम्बाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः हृदयात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिलनिलयात्मा सर्वयोगविनिसुतः वसुर्वसुमनः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा विश्वयोनिशुचिश्रवः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् आत्मा महाद्रिगुः महेश्वासो महीवर्ता श्रीनिवासः सतापतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः
अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्रीवाचस्पति उदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः संवर्तको वह्निर्नलितो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जन्मुर्नारायणो नरः असंज्ञेयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थ सिद्धसंकल्प सिद्धिः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षितिविष्टः प्रकाशनः ओजस्तेजो दुर्गिलरः प्रकाशात्मा प्रतापनः रुद्रः स्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुभो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामवृत्तान्तः कामः कामप्रदः प्रभुः युगादियुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिनन्तजित् विष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अभान्यनिरधिष्ठानः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृतः महर्षिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हरिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वृक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् विलासनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः सानदो ध्रुवः परद्रि परमस्पष्टः सुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतान् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्धोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टोर्भूर्धर्मयुगो महानखः नक्षत्रे नक्षत्री क्षमः श्यामः समीनः यज्ञयुजो महेशश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम्
अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्थिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवहृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृङ्गोक्ता कवीन्द्रो भुवि दक्षिणः सोमपो मृतपलसोमः पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोत्तमः अजो महारस्वाभाविरोजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिर्कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो कपिलो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोचितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमाली हरायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवस्तुत्सर्वद्रव्यासो वाचस्पतिर्यो निजः त्रिसामासामगः साम निर्वाणं भेषजं विषः सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवरेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वृत्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमदाम्बरः श्रीधर श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधर श्रीधर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गश्चतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्यनिर्विच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमि महावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेव कामपालः कामिकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्बुद्धिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकस्वभक्तिं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गनी वीरः विषमः शून्यो धृताशीलश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकद्रुः सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो
तृतीयो वृषो द्वितीयः सर्वशस्त्रवृताम्बरः प्रग्रहो विग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपातः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुरः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरो श्वत्थः चाणुरान्द्रनिषूदनः सहस्राक्षी सप्तजिह्वः सप्तैला सप्तवाहनः अमूर्तिरथो चित्रो भयकृद्भयनाशनः अणुर्बृहत्कृशः स्थूलो गुणगुणो महान् अद्भुतः स्वद्भुतः स्वास्य प्राग्वंशो वंशवर्धनः भारभृत्तवितो योगी योगीशः सर्वकामदः आश्रमश्रवणः श्यामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियायोः प्रियकृत्प्रीतिवर्धनः विहाय जगति ज्योतिः सुरुचिर्भुवो रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो भूतभुग्भोक्ता सुखदो नैकतो व्रजः अनिर्विण्यः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलव्ययः स्वस्तितः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रमोर्जितशासनः शब्दाधिकः शब्दसः शिशिरः सर्वैचरः अक्रूरपेशलो दक्षो दक्षिणः श्रवणामरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीचितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयं प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्युजरादिः भूर्भुवः स्वस्तरुस्तारः सपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञमुह्यमन्नमन्नादरेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खवृन्नन्दगी चक्रे शारङ्गगदाधरः रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नमः इति।
महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यदिदं शृणुयादित्यं यश्चापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रे अर्चमानवः वेदान्तको ब्राह्मणश्चाक्षत्रियो विजयी भवेत् वैश्योदनसमृद्धस्याशूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान् यः सदोत्थाय शुचिस्तत्कथमानसः सहस्रं वासुदेवस्य नाम्नामेतं प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् वदरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमदीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखं शान्तिः श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचराक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः सुरसासुरगन्धर्वक्षोरगराक्षसं जगद्वशे वर्तते तं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याभूक्षेत्रक्षेत्रज्ञ एव च सर्वाङ्गमानामाचारः प्रथमं परिकल्पते आचार्यप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यदेशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुवव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्यविच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजन्देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् अर्जुन उवाच पद्मभद्रविशालाक्ष पद्मनाभसोत्तम भक्तानामनुरक्तानां दाता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः नमोऽस्तमन्ताय सहस्रमूर्तये सहस्रपादाक्षिरोभावे सहस्रनामे पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः नमः कमलनाथाय नमस्ते जलशायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्प्रियाय कृष्णाय गोविन्दाय नमो नमः आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारं केशवं प्रतिगच्छति एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरिः
उपदं तं विजानि यात्र गोविन्दरैत्यागमम् सर्ववेदेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं समवाप्नोति स्तुत्वा देवं जनार्दनं यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालमेककालं वा क्रूरं सर्वव्यपोहति दयन्तेरिवस्तस्य सौम्या सर्वे सदा ग्रहाः वीर्यन्ते च पापानि स्तवे तस्मिन् प्रकीर्तिते येन ध्यातश्रुतो येनायं पठ्यते स्तवः दत्तानि सर्वदानानि सुराः सर्वे समर्चिताः इहलोके परे वापि न भयं विद्यते क्वचित् नाम्नां सहस्रं योगिते द्वादशां मम सन्निधौ शनैर्दहति पापानि कल्पकोटिशतानि च अश्वत्थसन्निधौ पार्थो ध्यात्वा मनसिकेशवम् पठेन्नाम सहस्रं तु गवाकोटिफलं लभेत् शिवालये पठे नित्यं तुलसी वनसंस्थितः नरो मुक्तिमाप्नोति चक्रपाणे वचो यथा ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति विलयं यान्ति पापानि चान्यपापस्य का कथा सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति इति श्रीमन्महाभारते संहितायां वैयासिक्यां मानुषासनिके पर्वणि दानधर्मेषु भीष्मयुधिष्ठिरसंवादे श्रीविष्णोः दिव्यसहस्रनामस्तोत्रं सम्पूर्णम्। अविनयमपनय विष्णो दमय मनश्रमय विषयमृगतृष्णां भूतदया विस्तारे दारय संसारसागरतः दिव्यधुनीमकरन्दे परिपदपरिभोगसच्चिदानन्दे श्रीपतिपदारविन्दे भवभयभेदच्छते वन्दे सत्यविवेदापगमे नाथ तवाहन्नमां कीनस्त्वम् सामुद्रो वितरङ्गः वचनसमुद्रो न तारङ्गः उद्धृतनगनगभितनुजतनुजकुलामित्रमित्रशशिदृष्टे दृष्टे भवति प्रभवति न भवति किं भवति तिरस्कारः मत्स्यादिभिरवतारीरवतारवतावता सदा वसुधां परमेश्वर परिपाल्यो भवता भवतापभीतोऽहम् दामोदर गुणवन्दिर सुन्दर वदनारविन्द गोविन्द भवजलधिमथन मन्दर परमन्दर मकनयत्वं मे नारायण करुणामय शरणं वरवाणि तावकौ शरणौ इति षट्पदी मदीये वदन सरोजे सदा वसतु। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मराम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मराम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मराम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मराम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मराम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मराम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मराम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मराम। नमो देव्यै महादेव्यै शिवायै सततं नमः।
नमः प्रकृते भद्रायै नियतां प्रणतास्मतां नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियतां प्रणतास्मतां नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियतां प्रणतास्मतां नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियतां प्रणतास्मतां नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियतां प्रणतास्मतां नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियतां प्रणतास्मतां नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियतां प्रणतास्मतां नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियतां प्रणतास्मतां नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे नमः शिवाय रुद्राय स्मरारे शूलपाणवे विशान्तकाय घोराय नमः पूर्णाय शम्भवे सगळ्यांनी जागेवरती बसा. सगळ्यांना पन्हा आहे त्या आधी घ्या मग प्रसाद घ्या. हे बघ किती पन्हा झाल्यावर जागे. करोति वाचालं अमूल्यं गयते
कथं भीष्मं सङ्ख्ये द्रोणैश्च मधुसूदन विशुभिः प्रतियोत्स्यामि पूजाः परिसूदन गुरुं नत्वा महानुभावान् श्रेयो भोक्तुं वैश्यमपीह लोके मत्वार्थकामाः सर्वसुहृदिनैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतन्यो गरीयो यद्वा जयेम यदिवानो जयेयुः ज्ञाने महत्त्वा न जिजीविषामस्तेव स्थिताः कार्पण्यदोषो भगवत्स्वभाव पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शान्तिमान् त्वां प्रपन्नम् न हि प्रपश्यामि महावनृत्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जय उवाच एवमुक्त्वा ऋषिकेशः गुडाकेशः परन्तप न योत्सेति गोविन्दमुक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषिदन्तमिदं वचः श्रीभगवानुवाच अशोचानन्दशोचस्मन्नद्यावादांशभाषसे गतासु न गतासु शोचन्ति पण्डिताः न वेदामैषातु नासन्तन्त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारै यौवनै जरा तथा देहान्तरप्राप्तिर्धीरस्तप्रमहीयति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्थाविष्टस्तु भारत यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्तत्त्वदर्शी अविनाशी तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्तहि मे देहा नित्यस्योक्ता शरीरिणः अनाशीनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यशैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यश्शाश्वतोऽयं पुराणो नान्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं कथं स पुरुषः पार्थ घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शास्त्राणि नैनवतः न चेदयन्त्यापो न शोषयति मारुतः अच्छेद्यो यमदायो यमप्रेत्यो शोष एव च नित्यः सर्वगतस्थाणुर्जजोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविदायोऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि
तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्भूमि जन्ममृतस्य च तस्माद् वैहार्येण त्वं शोचितुमर्हसि अव्यक्तानि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवध्यो यन्ते सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मं चावेक्ष्य न विकम्पितुमर्हसि धर्माद्युद्धात् श्रेयोऽन्यक्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुविनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं च करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि करिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं व्यस्ते महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यमानाश्चमुपदिश्यन्ति लकायिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गैः जित्वा वा भोक्ष्यसे महीम् तस्मादुत्थित कौन्तेय विद्याय निश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते लीलासान्ते बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मफलं प्रहास्यसि नेहाविक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेव गुरुनन्दन बहुशाखावनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं च वदन्त्यविपश्चितः वेदवादरता पार्थनान्यदस्तीतिवादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया वरुदचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते वैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् यावानर्थ उदपाने सर्वतः संवृतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्धो समो भूत्वा समत्वयोगोचरे दुरेणैव कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ फलहेतवः बुद्धियुक्तो जहातीह मे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं
श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रज्ञाते यदा स्थास्यति निश्चला समाधावचला बुद्धिः सदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमासीतौ रचेत किम्। श्रीभगवानुवाच प्रजापति यथा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहः वीतरागभयक्रोधस्थितैर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मोगानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य कर्मदृष्ट्वा निवर्तते। यततो यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः संगस्तेषूपजायते संगात् संजायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैश्च विषयानिन्द्रियैश्चरम् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते। प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य नायुक्तस्य भावना न चाभावयतः शान्तिर्शान्तस्य कुतः सुखम्। इन्द्रियाणां विचरतां यन्मनो निरीयते तदस्य हरति प्रज्ञां वायुर्नावमिहांसि। तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी। यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। आहूयमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत्कामायं प्रविशन्ति सर्वे। स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान्